प्रदमानो निवेशयामृतं च हिरण्येन सवितारधेन देवो जाति भुवनानि पश्यन् ॐ भूर्भुवस्वः काश्यपुत्रः रक्तवर्णः भगवान् सूर्य यः गच्छ यः तिष्ठ पूजार्थे त्वम् आवाहयामि स्थापयामि जलं गृहीत्वा विरात्मे पाण्डवाजला जलं गृहीत्वा ॐ इमं देवे ते गौतम ऋषि अनुष्टुभ छन्दः सोमो देवताः सोमावाहने विनियोगः ॐ आग्नेः चतुष्कोणेः श्वेतमण्डले श्वेतपुष्पाक्षैरावाय स्थापितः ॐ इमं देवाय शपथनागो महदे क्षेत्राय महदे ज्येष्ठाय महदे धनराजाय निसेन्द्राय इममुषे पुत्रमषे गो भौमिराजा सोमोऽस्माकं ब्राह्मणानागो राजः ॐ भूर्वस्वः सरवन्ते द्वेषे ध्वाङ्गिरसगोत्रः शुक्लवर्णः भगवान् सोमः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि जलं गृहीत्वा ॐ अग्निमूर्धे मन्त्रस्य विरुवारिषे गायत्री छन्दः ओङ्कारो देवताः ओङ्कारावाहने विनियोगः ॐ दक्षिणे त्रिकोणे त्र्यंगुले रक्तभौमः रक्तपुष्पाक्षैर्स्थापितः ॐ अग्निमूर्धादिवककुतुपदे पृथिव्यामायामाभागारेताकांशजन्वदे ॐ भूर्भुवस्वः शरवन्ते द्वेषे भारद्वाजगोत्रः रक्तवर्णः भगवन् भौमः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि ॐ जलं गृहीत्वा ॐ उद्भिदश्वेते मन्त्रस्य परमेष्टिरिषितृषु छन्दः बुधो देवताः बुधावाहने विनियोगः ॐ ईशाने बाणाकारे पीतमण्डले उदण्डमुखः पीतं बुधपीतपुष्पाक्षैरावाह्येतः ॐ उद्भिदश्वायग्ने प्रतिजाग्रः त्वमिष्टामूर्ते सर्वे यथा महन्नस्मिन् दस्ते यजमानस्य शीलतः ॐ भूर्भुवस्वः मघद्वेषे ध्वाङ्गिरसगोत्रः वेदवर्णः भगवान् बुधः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि जलं गृहीत्वा ॐ बृहस्पते इति मन्त्रस्य गर्गऋषिः तिष्ठौ छन्दः बृहस्पति देवताः बृहस्पतिर्वाहने विनियोगः ॐ उत्तरे दीर्घचतुरस्ते षडङ्गुले पीतमण्डले पीतं गुरुः पीतपुष्प अक्षतेरावाह्येतः ॐ बृहस्पतये अति अतर्यो अर्हामदिभातिक्रमन्तो जनेको यदि यशवरित प्रजादशमान् द्रविणं देहि चित्रं महा ॐ भूर्भुवस्वः सिन्धुवद्वेषे ध्वाङ्गिरसगोत्रः वेदवर्णः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि जलं गृहीत्वा ॐ अन्नादपरिश्रुतो इति प्रजापते सरस्वते इन्द्रः ऋषयः जगति छन्दः शुक्रो देवताः शुक्रावाहने विनियोगः ॐ पूर्वे पञ्चकोणे नवाङ्गुले श्वेतमण्डले श्वेतपुष्प अक्षतेरावाह्येतः ॐ अन्नादपरिश्रुतो रसो ब्राह्मणः भविभक्षत्रं पयः सोमा प्रजापतिरितेनः सत्यमिन्द्रविभानगो शुक्रमन्ध्यस्य इन्द्रस्य इन्द्राय इदम् अमृतं मधु मधु ॐ भूर्भुवस्वः भोजगवर्द्वेषे भार्गवस्गोत्रः शुक्लवर्णः भगवान् शुक्रः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि जलं गृहीत्वा ॐ शन्नो देवे दद्याथर्वणऋषिः गायत्री छन्दः शनिदेवता शन्यावाहने विनियोगः ॐ पश्चिमे धनुषाकारे द्वादशाङ्गुले कृष्णमण्डले पराङ्गमुखः शनिः कृष्णगन्धक्षरावाह्येतः ॐ शन्नो देवे रविष्टयः आपो भवन्तु वेदहे संयो रवि सर्वन्तु नः ॐ भूर्भुवस्वः स्वराष्ट्रवद्वेषे काश्यपगोत्रः रक्तवर्णः कृष्णवर्णः भगवान् शनेश्वरः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि ॐ छन्दः ॐ कया नक्षत्राणि मन्त्रस्य वामदेव ऋषि गायत्री छन्दः राहदार देवताः राहदार वाहने विनियोगः ॐ नैऋत्यः
सर्वाकारे द्वादशाङ्गुले कृष्णमण्डले दक्षिणाभिमुखं राहु कृष्णगन्धक्षिरावाहितः ओम गया नक्षत्राणि आभूमदुदेः सदा व्रता शखा गया तिष्ठाव्रताः ओम भूर्वश्वः रठिनी यष्पुरोद्भवः पठिनी यष्गोत्रः कृष्णवर्णः भगवन् राहु यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि ओम जलं गृहीत्वा ओम केतुकर्णे मंत्रस्य मधुछन्दः ऋषिगात्री छन्दः केतुरार्देवता केतुरावाहने विनियोगः ओम वायव्ये ध्वजाकारे षडङ्गुले मण्डले दक्षिणाभिमुखं धूम्रकेतुगन्धक्षिरावाहितः ओम केतुकर्णवे केतवेशो मिर्यावारेशमुखविरजायता ओम भूर्वश्वः अंतर्वेदीद्भवः जयमनि यज्ञोत्रः धूम्रवर्णः भगवन् केतु यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि फिर आत्मनि चावल पकड़ दिला ओम भूर्वश्वः भगवान् मध्ये सूर्यः दक्षिणभाम्बा सर्वे यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि ओम भूर्वश्वः आग्ने चन्द्रः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि ओम भूर्वश्वः दक्षिणे भौम यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि ओम भूर्वश्वः वायव्ये राहु यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि ओम भूर्वश्वः पश्चिमे शनेश्वरः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि ओम भूर्वश्वः आग्नेय केतुः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि ओम भूर्वश्वः उत्तरे देव गुरु बृहस्पति यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि ओम भूर्वश्वः ईशाने बुधः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि ओम भूर्वश्वः पूर्वे शुक्रः यः गच्छ यः तिष्ठः पूजार्थे त्वम् आवाहयामि स्थापयामि ओम अक्षते रक्षता को ढेंगावे बीच में चला जला ओम अक्षते रावाहनम